वाल्मीकीय रामायणम बालकांडम तृतीय सर्ग। श्रुत्वा वस्तु समग्रम तद् धर्मार्थम सहितम हितम व्यक्तमन्वे सते भूयो यद् वृत्तम तस्य धीमतः उपस्पृश्योदकं सम्यग् मुनिः स्थित्वा कृतांजलिः प्राचीनाग्रेषु दर्भेषु धर्मे नान्वे सते गतिम् राम लक्ष्मण सीता भी राज्ञा दशरथेन च सभायेर्न स राष्ट्रेण यत् प्राप्तं तत्र तत्त्वतः हसितं भासितं चैव गतिर्यावच्च चेष्टितं तत्सर्वं धर्मवीर्येण यथावत् संप्रपश्यति स्वीतृतीयेन च तथा यत् प्राप्तं चरता वने सत्यसंधेन रामेण तत्सर्वं चान्ववेक्षत तत्पश्यति धर्मात्मा तत्सर्वं योगमास्थितः पुरा यत्तत्र निर्वृत्तं पाणावामलकं यथा तत्सर्वं तत्त्वतो दृष्ट्वा धर्मेन स महामतिः अभिरामस्य रामस्य तत्सर्वं कर्तुमुद्यतः कामार्थगुणसंयुक्तं धर्मार्थगुणविस्तरं समुद्रमिव रत्नाढ्यं सर्वश्रुतिमनोहरं स यथा कथितं पूर्वं नारदेन महात्मना रघुवंशस्य चरितं चकार भगवान् मुनिः जन्म रामस्य समुहत वीर्यं सर्वानुकूलतां लोकस्य प्रियतां शान्तिं सौम्यतां सत्यशीलतां नानाचित्रः कथाश्चान्या विश्वामित्रसहायने जानक्याश्च विवाहं च धनुगश्च विभेदनं राम राम विवादं च गुणान् दासरथेस्तथा तथा भीषेकं रामस्य कैकेय्या दुष्टभावतां विधातं चाभिषेकस्य रामस्य च विवासनं राज्ञः शोकं विलाघं च परलोकस्य चाश्रयं प्रकृतीनां विषादं च प्रकृतीनां विसर्जनम् निषादाधिपसंवादं सुतोपावर्तनं तथा गंगायाश्चापि संतारे भरद्राजस्य दर्शनं भरद्राजाभ्ययुज्ञानचित्रकूटस्य दर्शनं वास्तुकर्मनिवेशं च भरतागमनं तथा प्रसादनं च रामस्य पितुश्च सलिलक्रियां पादुकाग्रायाभिषेकं च नन्द्रीग्रामनिवासनं दण्डकारण्यगमनं विराधस्य वधं तथा दर्शनं शरभङ्गस्य सुतीक्ष्णेन समागमं अनसूया समाख्यां च अंगरागस्य चार्पणं दर्शनं चाप्यगस्तस्य धनुषो ग्रहणं तथा शूर्पणखाश्च संवादं विरूपकवरं तथा बधं खरत्रशिरोऽसौ रुत्थानं रावणस्य च मारीचस्य बधं चैव वैदेह्याहरणं तथा राघवस्य विलापं च गृध्रराजनिबर्हणं कबन्धदर्शनं चैव पम्पायाश्चापि दर्शनं सबरीदर्शनं चैव फलमूलासनं तथा प्रलपं चैव पम्पायां हनुमद्दर्शनं तथा ऋष्यमुखस्य गमनं सुग्रीवेण समागमं प्रत्युत्पादनं सख्यं वालीसुग्रीवविग्रहं वालीप्रमथनं चैव सुग्रीवप्रतिपादनं ताराविलापं समयं वर्षरात्रनिवासनं कोपं राघवसिंहस्य बलानामुपसंग्रहं दिशः प्रस्थापनं चैव पृथिव्याश्च निवेदनं अङ्गुलीयकदानं च ऋक्षस्य विलदर्शनं प्रायोपवेशनं चैव सम्पातेश्चापि दर्शनं पर्वतारोहणं चैव सागरस्यापि लङ्घनं समुद्रवचनाच्चैव मैनकस्य च दर्शनं राक्षसीतर्जनं चैव छायाग्राहस्य दर्शनं सिंहिकायश्च निधिनं लङ्कामलयदर्शनं रात्रौ लङ्काप्रवेशं च एकस्यापि विचिन्तनम् अपानभूमिगमन भवरोधस्य दर्शनं
दर्शनम रावणस्यापि पुष्पकस्य च दर्शनम अशोकवणिकायां सीतायश्चापि दर्शनम अभिज्ञान प्रदानम च सीतायश्चापि भासनम राक्षसी तर्जनम चैव त्रिजटा स्वप्न दर्शनम मणि प्रदानम सीताया वृक्षभंगम तथैव च राक्षसी विद्रवम चैव किंकराणाम निबर्हणम ग्रहणम वायुसूनोश्चो लंका दाहाभिगर्जनम प्रतिप्लवननेवाथ मधुनाम हरणम तथा राघवाश्वासनम चैव मणिनिर्यातनम तथा संगमम च समुद्रेण नलसेतुश्च बंधनम प्रतारम च समुद्रस्य रात्रो लंकावरोधनम विभीषणेन सत्संगम वधोपाय निवेदनम कुंभकर्णस्य निधनम मेघनाद निबर्हणम रावणस्य विनाशम च सीता वाप्ति मरहि पुरे विभीषणाभिषेकम च पुष्पकस्य च दर्शनम अयोध्यायाश्च गमनम भरतराज समागमम प्रेषणम वायुपुत्रस्य भरतेन समागमम रामाभिषेकाभ्युदयम सर्वसैन्य विसर्जनम स्वराष्ट्र रंजनम चैव वैदेह्याश्च विसर्जनम अनागतम च यत्किंचित् रामस्य वसुधातले तच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे तृतीयसर्गः।